सदहस्पदये नमस्तकेना पुरोहाणां चक्षुषे नमो देवै नमः प्रदेवे सप्रदसभां मे गोपाय एतसभ्याः सभासदः तानीन्द्रियावतः क्रो सर्वमायुर्पादतः शुक्लाम्बरधरं विष्णुं दशवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविष्णोपशान्ते अगजाननपद्मार्गं गजाननमर्निशम् अनेकदन्तं भक्तानामेकदन्तवास्मये गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः आपदापहर्तारं धातारान्तरसम्पदां लोकाभिरामं श्रीरामं भयो भयो नमाम्यहम् आगम्याम् ॐ अच्युताय नमः ॐ अनन्ताय नमः ॐ गोविन्दाय नमः हस्तो प्रक्षाल्य अपहुवत्कृत्य ओम केशवाय माधवाय गोविंदाय विष्णुवे नमः मसूदराय त्रिविक्रमाय वामनाय श्रीधराय ऋषिकेशाय पद्मनाभाय दामोदराय नमः ओम शंकरनाय वासुदेवाय प्रद्युम्नाय नमः निरुद्धाय नमः आदोक्षराय नमः पुरुषोत्तमाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमः उच्चिष्टन्तो भूतपिशाचाः एते समूलेन ब्रह्मकर्म समारभेन पवित्र प्राणानायम्यः अमृत ब्रह्म भूर्भुवस्वरो अमृत ब्रह्म भूर्भुवस्वरो मम उपासना समस्त दुर्चक्षद्वारा श्री परमेश्वर प्रीत्यर्थम शुभे शोभन मुहूर्ते आद्य ब्रह्मणादि प्राप्ते श्री श्वेतराकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथम पादे चौंचद्वीपे रमणिकवर्षे ऐन्द्रकण्ठे भूमण्डलस्य पश्चिमे पार्श्वे मेरोः अस्मिन् वर्तमानेन व्यवहारिकचन्द्रमानेन अस्यां प्रभवादि षष्टि संवत्सराणां मध्ये विकृतिनाम संवत्सरे उत्तरायणे ग्रीष्म ऋतौ ज्येष्ठमासे शुक्लपक्षे शुभादितो सूर्योदयाय अष्टम्यां शुभवासरः वासरस्तु भानुवासरयुक्तायां शुभयोग शुभकरण शुभ नक्षत्र एवं गुण विशेषनिष्ठायाम् अस्यां शुभागवश्रीमान्याः यजमानस्य गोत्रोद्भवस्य दुर्वास महर्षि गोत्रोद्भवस्य उदयभास्करराव यखला नामधेयस्य बालसरस्वती नाम्यः उदयशंकर नामधेयस्य श्रीलता नाम्यः सकुटुम्बस्य सभातृकस्य सबान्धवस्य वडिपाल गोत्रोद्भवस्य सुधीर गोगु नामधेयस्य अनुराधा नाम्यः सकुटुम्बस्य सभातृकस्य लोहित गोत्रोद्भवस्य केदार चिंतपल्ली नामधेयस्य मीनाक्षी नाम्यः सकुटुम्बस्य सभातृकस्य सबान्धवस्य शिवगोत्रोद्भवस्य राजगोपाल नामधेयस्य कल्पना नाम्याः ईश्वर नामधेयस्य जाह्नवी नाम्याः सह कुटुम्बानाः क्षेमस्थैर्यारोग्य ऐश्वर्यावृद्ध्यर्थम् अस्यजमानस्य गोत्रोद्भवस्य श्रीवत्सद गोत्रोद्भवस्य राजेश्वरराव शर्मणः धर्मपत्न्याः ज्योति नाम्याः अस्य कुमारस्य शशिधर कुमारस्य दितिकुमारस्य राधाकृष्णनामधेयस्य सह कुटुम्बानाः सम्भ्रातॄणां क्षेमस्थैर्य विजयवेद्यारोग्य ऐश्वर्यावृद्ध्यर्थम् अस्यजमानस्य गोत्रोद्भवस्य साङ्ख्यास्य गोत्रोद्भवस्य वेङ्कटेशवीरनामधेयस्य धर्मपत्न्याः अरुणानाम्याः अश्विन कुमारस्य सह कुटुम्बानां सम्भ्रातॄणां क्षेमस्थैर्य विजयवेद्यारोग्य ऐश्वर्यावृद्ध्यर्थम् भवानी शंकर सांब सदाशिव परमेश्वर प्रीत्यर्थम् पंचामृत स्नपन पूजां जगरिचे अस्य जमानस्य गोत्रस्य काश्यपस्य गोत्रोद्भवस्य पद्माकरराव नामधेयस्य शारदा नाम्नी कृष्णमोहन नामधेयस्य श्रीवाणी नाम्याः श्रीवैष्णव नामधेयस्य सह कुटुम्बानां सम्भ्रातॄणां सपरिवाराणां क्षेमस्थैर्यविजयवेद्यारोग्य ऐश्वर्यावृद्ध्यर्थं भवानी शंकरदेवताभ्यो नमः पंचामृत स्नपन पूजां जगरिष्ये. Anyone sponsors? Please give your names. Anybody? ध्यानम् ओम भगवान विश्वेश्वराय त्र्यंबकाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्.
भवानी शङ्करदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि रत्नसिंहासनं समर्पयामि आवाहनानन्तरे पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि ओम शङ्खपूजार्थं करिष्ये शङ्खस्य शुद्धोदकं पूरयित्वा गन्धाक्षतः पत्रः पुष्पैरभ्यर्च ओम शङ्खमूले परब्रह्मणमावाहयामि शङ्खाग्रे तु सरस्वतीमावाहयामि गङ्गस्य वर्णमावाहयामि ओम त्रिवारगात्रे मन्त्रपठनं कृत्वा मम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मूर्तिध्यानं कृत्वा ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् ऊर्वारुकमो बन्धनान् मृत्योर्मोक्षमहमृतात् ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ओम पाञ्चजन्याय विद्महे पावमानाय तन्नो शङ्खः प्रचोदयात् शङ्खोदकेन पूजाद्रव्याणि प्रोक्षयेत् देवं प्रोक्षयेत् आत्मानम् अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सभाभ्याभ्यन्तरः शुचिः भव शुचिः भव पुण्डरीकाक्षाय नमः पवमानस्वर्जनः पवित्रेण विचर्चने यः पूता स पुनः तमः पुनन्त भवोदय पुनन्त विश्वायवः जातवेदः पवित्रमदे पवित्रेण गुणायव शुक्रेण देवदीप्यते अग्ने कृत्वा क्रतोकं वृणं यत्ते पवित्रमसि अग्ने विष्णुमन्त्र ब्रह्मतेन पुनीमहे उभाभ्यां देवभृतः पवित्रेण भवेन च इदं ब्रह्म पुनीमहे वैश्वादेवी पुनसी देव्यागाः यस्ते पक्वीतमविदवृत्ताः तयामलकृतवाद्येन वैनस्यावामदेवरैनः वैश्वानरवरश्मिर्भीम्रामानो वासप्राणेन च वयोभूः ध्यानादि वैसापयोभिः वृतावली विघ्नेमाभैकां पुरोगच्छस्वस्नुभिः वशिष्ठैरमनुभिः अग्नेन दक्षिणे पुरायमः येन देवा पुनः येनापो हिकञ्जतः येन ब्रह्मणः इदं ब्रह्म पुनीमहे यः पापानि दद्येति ऋषभिस्तम्भसंवृतं तस्मै सरस्वती गृहे क्षीरकं सर्पिर्मदकं पावमानि सत्कनीः सदुगाय सदस्तुतः येन देवा पवित्रेण तेन सहस्रधारेण प्राजापत्यं पवित्रं शतोऽध्यामुनिर्म्यं पूतं ब्रह्मपुनिः सोमसुतनाथमीच्च झातवेदा मूर्जन्तावनादो ओम शान्तिः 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 भवानी शङ्करदेवताभ्यो नमः ध्यान आवाहन षोडशोपचार पूजा आदि समर्पयामि ओम प्रथमेन शुद्धोदकस्नानम् ओम हर नमः पार्वतीपते हर महादेव ओम आपो इष्टमयो भुवः महेरणाय दक्षते योऽवश्यवदमहोरगः तस्य भार्यतेनः कुशरीरवमातरः तस्माकलङ्कमामवो यत्सक्षयाय जन्मदः आपो जनयदाधनः शुद्धोदकस्नानं समर्पयामि ओम शान्तिः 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 अवशिरोदकस्नानम् हर हर नमः पार्वतीपतये हर महादेव ओम आप्याय सदने सदे विश्वदत्सामरश्मयम् भवावाजसङ्गदे ओम शान्तिः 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 ओम आप्याय सदने सदे विश्वदहरोमवृष्मयम् भवावाजसङ्गदे ओम शान्तिः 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 ओम आप्याय सदने सदे विश्वतः सोमरश्मयम् भवावाजस्वसङ्गदे ओम क्षीरेण स्नपयामि ओम शान्तिः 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 भवानी शङ्करदेवताभ्यो नमः ओम आप्याय सदने सदे विश्वतः सोमरश्मयम् भवावाजस्वसङ्गदे ओम शान्तिः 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 क्षीरेण स्नपयामि भवानी शङ्करदेवताभ्यो नमः क्षीरोदकस्नानन्तरे शुद्धोदकस्नानम्